श्रीयन्त्रोद्धारक हनुमतिस्तोत्रम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण
पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः। यः करोति यत्र संदेहं सः याति नरकं ध्रुवं। यन्त्रोद्धारक स्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारम् अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः। यः करोति यत्र संदेहं सः याति नरकं ध्रुवं। यन्त्रोद्धारक स्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं
अक्षिणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोति यत्र संदेहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं अक्षिणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोति यत्र संदेहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं
त्रिसत्नकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जिलं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारम् अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिसत्नकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जिलं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारम् अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं
सः याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशलोकसंयुतं। श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। पीनवृतं महाबाहुं सर्वशत्रुनिवारणं। रामप्रियतं देवं भक्ताभीष्टप्रदायिकं। नानारत्नसमायुक्तं कुण्डलादिविराजितं। द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं। त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं। पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं। चतुर्भुजं महाकायं सर्ववैष्णवशेखरं। गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं। हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं। प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं। सर्वदाभीष्टदातारं सत्तावैदृढमहवे। अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं। कपीनां प्राणदातारं अक्षणादिप्राणहन्तारं। लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं। किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह। धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां विद्यार्थी लभते विद्यां। धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोति यत्र सन्देहं सः याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशलोकसंयुतं। श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। पीनवृतं महाबाहुं सर्वशत्रुनिवारणं। रामप्रियतं देवं भक्ताभीष्टप्रदायिकं। नानारत्नसमायुक्तं कुण्डलादिविराजितं। द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं। त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं। पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं। चतुर्भुजं महाकायं सर्ववैष्णवशेखरं। गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं। हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं। प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं। सर्वदाभीष्टदातारं सत्तावैदृढमहवे। अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं। कपीनां प्राणदातारं अक्षणादिप्राणहन्तारं। लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं। किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह। धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः।
भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारम् अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृतं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशतकोटिबीजसंयुक्तं द्वादशावर्ती प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रं प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन सर्ववाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सत्तावैदृढमहवे अञ्जनागर्भसम्भूतं
सर्वशास्त्रविशारदं कपीनां प्राणदातारम् अक्षणादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सभक्तिः सेव्यमानं निपोतमिह धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं सः याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते श्रीहनुमतिस्तोत्रं सम्पूर्णम्।